ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ పరమేశ్వరుడు అర్ధనారీశ్వర స్వరూపమని మనందరికీ తెలుసు ఇతడు ప్రతిరోజు ప్రదోషకాలంలో మన మధ్యనే తిరుగుతూ ఉంటాడు ఈ సమయంలో శివారాధన ఎంతో శ్రేష్టం ప్రత్యేకించి ఈ అర్ధనారీశ్వర స్తోత్రాన్ని పఠించడం కానీ వినడం కానీ చేయడం వలన ఏ కార్యమైనా సిద్ధిస్తుంది ఏ కోరికైనా తీరుతుందని పెద్దలు చెప్తున్నారు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్లయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కంటే వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ అర్ధనారీశ్వర స్తోత్ర कर्पूरगौरार्थशरीरकाय धम्मिल्लिकायै च जटाधराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमशिवाय <laughs> कस्तूरिकाकुङ्कुमचर्चितायै चितारजः पुञ्जविचर्चितायै कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय झणत्पणत्कर्णनूपुरायै पादाब्जराजत् फणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय नमः शिवायै च नम शिवाय विशालनीलोत्पललोचनायै विकाशीपङ्केरुहलोचनाय समीक्षणायै विषमीक्षणाय नम शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय अम्बोधरशामलकुन्तलायै तटिप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रै नम शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय <laughs> प्रदीपरत्नोज्ज्वलकुण्डलायै शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय एतत् पठे दष्टकमिष्टदं यो भक्त्या सामान्यो भुवि दीर्घजीवी सौभाग्यमनन्तकालम् भूयात् सदा भूयात् सदा तस्य समस्तसिद्धिः इति श्रीमच्छङ्कराचार्यकृत अर्धनारीश्वरस्तोत्रम् यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा शङ्करा नमोऽस्तु ते सर्वं श्रीशिवार्पणमस्ति